ఎవరు దలచిన అంత మాత్రమే నీవు ఎంత మాత్రమున ఎవరు దలచిన అంత మాత్రమే నీవు ప్రవీణ్ पात्रप्रक्षालनं करोतु अहं पूजासामग्रीम् आनयामि। किमर्थं पितामह? आन्लैन् द्वारा पूजा सामग्रीम् आदेशं करोमि। मन्दिरप्रवेशस्य चीटिका स्वीकरणार्थं QR कोड् उपयोगः कर्तुं शक्यते खलु? मोबैल् द्वारा च दानादिकं कर्तुं शक्यते। अर्चनायाः चीटिका च आन्लैन् द्वारा स्वीकर्तुं शक्यते खलु? नमस्कारं महोदय। दर्शनं सम्यक् अभयत् किम्? मनोहरमभवत् सत्यनारायण। अस्तु महोदय, भद्रम्। भवान् जानाति वा, एकस्मिन् दिने उपवासमग्ना तव माता देवालये प्रदक्षिणानि कुर्वती चक्षुभ्रमणकारणेन अधः पतिता आसीत्। तस्मिन् दिने एषः गोरक्षकः एव तां सावधानं वैद्यालयं प्रति नीत्वा शक्तिवर्धकं सेलैन् औषधं दापयित्वा मां प्रति समाचारं प्रेषितवान्। एतादृशम् उपचारं तव प्रियतमाः आन्लैन् वितरणकर्मिणः कुर्वन्ति किं? वद। वत्स, पश्यतु, अत्र किं दृश्यते? क्लेशम् अनुभवन्तः जनाः, परस्परं सल्लापन्तः वृद्धाः, क्रीडन्तः बालाः, केनचित् भक्तेन सह भाषमाणः अर्चकः च दृश्यन्ते पितामह। आम्, एतदेव मन्दिरं प्रति आगमनस्य पृष्ठतः विद्यमानस्य तत्त्वस्य मूलं स्वरूपम्। अस्मिन् प्राङ्गणे केषुचित् निमिषेषु एव अस्मभ्यं बहवः मानवसम्बन्धाः कल्पिताः भवन्ति। कञ्चित् कालं विमृशामः चेत् अस्मभ्यम् एतत् सर्वं ज्ञायते। पश्यतु, एकस्य मुखे आनन्दः, अन्यस्य अपरं प्रति सहायम्, अपरस्य हृदये भक्तिपारवश्यम्, एवं सर्वम् अपि अत्र जीवनस्य सत्यता दृश्यमानम् अस्ति। सामान्यतया वयं मन्दिरं दैवदर्शनार्थम् आगच्छामः, किन्तु तस्मिन् एव समये विभिन्नानां जनानां दर्शनं भवति। विभिन्नैः जनैः सह सम्भाषणम् अपि कुर्मः, परिचयान् प्राप्नुमः, तान् प्रवर्धयामः च। आन्लैन् द्वारा दानं कर्तुं शक्यते, किन्तु तव मित्रस्य मातुः अस्वस्थतायाः विषयं ज्ञातुम् अवकाशः न भविष्यत्। आन्लैन् द्वारा पूजासामग्री प्राप्तुं शक्यते, किन्तु तव पितुः बाल्यकालस्य स्थलानि स्मर्तुं प्राप्तुम् अवसरं त्यक्तवान् अभविष्यत्।
मन्दिरस्य प्रवेशं कृत्वा तत् प्राङ्गणे जनानां परिशीलनं कुर्मः चेत् अस्मासु उद्भूयमानम् एकं प्रकाशं वयम् अनुभवामः। जनेषु विद्यमाना सङ्घटनशक्तिः अस्माभिः न विस्मर्तव्या। हरि ओम्। हरि ओं पितामह। हरि ओम्। किं पल्लवी, कथम् अस्ति भवती? को विशेषः? पितामह, एम्सेट् परीक्षायां मया उत्तमस्थानं प्राप्तम्। अत एव अहं देवालये सर्वेभ्यः प्रसादं वितरन्ती अस्मि। अभिनन्दनानि। धन्यवादः। एषः मम पौत्रः मुम्बै महानगरे IIT महाविद्यालये BTech पठन् अस्ति। हरि ओम्। हरि ओम्। दृष्टवन्तः खलु, विज्ञानं केवलं साधनम् अस्ति, तदेव जीवनं न। यान्त्रिकजीवनं जीवनं नैव। जनैः सह मिलित्वा अवस्थानम् अभ्यस्तव्यं। परस्परसामञ्जस्येन परस्परसहकारेण अन्योन्यजीवनं यापनीयम्। एतदेव वास्तविकजीवनं। तादृशम् अवसरं कल्पयति देवालयः। देवालयः एकं सांस्कृतिकसामाजिकक्षेत्रं। सर्वेषां जीवनस्य जीविकाकल्पनार्थं विद्यमानम् एकम् आर्थिककेन्द्रम् अपि। मानवसम्बन्धानां संवर्धकं, विद्याप्रदायकं, ज्ञानविज्ञानप्रवर्धकं च विशिष्टक्षेत्रं देवालयः। जीवनस्य मानसिकं शारीरकसमस्यानां परिष्कारयोग्यं वैद्यालयः एव देवालयः। देवालयं प्रति प्रत्यक्षतया आगमनेन एतादृशानां विभिन्नविषयाणाम् अवगमनं भवति। सर्वे स्मरन्तु। धन्यवादः।